प्यारे भक्तों, माता लक्ष्मी जिस घर में विराजमान होती हैं वहाँ धन, सुख और समृद्धि की कमी कभी भी नहीं आती है। लेकिन यदि आपको आर्थिक तंगी, रुका हुआ पैसा या व्यापार में नुकसान का सामना करना पड़ रहा है तो घबराने की ज़रूरत बिल्कुल भी नहीं है। आज हम आपको एक अद्भुत चमत्कारी महालक्ष्मी मंत्र बताने जा रहे हैं, जिसे आपको केवल 108 बार जाप करना है। इस मंत्र के जाप करने से आपको अचानक धन की प्राप्ति हो जाएगी, रुका हुआ पैसा वापस आने लगेगा, घर और नौकरी में तरक्की मिल जाएगी, माँ लक्ष्मी की कृपा से भाग्य चमक उठेगा और जीवन में सुख, शांति और बरकत बनी रहेगी। अगर आप इस मंत्र का जाप करने में असमर्थ हैं तो आप इस वीडियो को अपने फ़ोन पर या स्पीकर पर चलाकर सुनें। ऐसा करने से भी आपको माँ लक्ष्मी की असीम कृपा प्राप्त हो जाएगी। माँ लक्ष्मी का आशीर्वाद पाने के लिए इस वीडियो को लाइक और चैनल को सब्सक्राइब ज़रूर कर दीजिए और कमेंट बॉक्स में जय माँ लक्ष्मी अवश्य लिख दीजिए। तो चलिए भक्तों, मंत्र का जाप करना प्रारंभ करते हैं। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मी नारायणाय नमः। धनं मे देहि, सर्वसौख्यं। कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ। लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि, सर्वसौख्यं कुरु कुरु स्वाहा। ॐ। लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा। ॐ लक्ष्मीनारायणाय नमः। धनं मे देहि सर्वसौख्यं कुरु कुरु स्वाहा।